समैक्य प्रसंगे ह्ययं प्रतिमूर्तिराजः कनिष्ठिकाधिष्ठितकूटनीतिराजः। सकलेपि विश्वे इतिहासे संभवतः अद्वितीयः एव असौ नायकः, येन युगपदेव बहुविधविकटाह्वानानां साम्मुख्यं स्यादनुभूतं। यदीय निर्णयेनैकेन कोटिकोटिजनानां नियतिनियोजनं स्यात् सञ्जातम्, अथ यदीयसमुचितनीतिनिर्धारणेन सम्पूर्णराष्ट्रस्यैव भावि ऐतिह्यनिरूपणं जातं स्यात् सम्प्रकाशितम्। आम्, लक्षयामो वयं भवदुत्प्रेक्षितमेव लौहपुरुषं सरदार वल्लभभाई पटेलम्। भारतस्य स्वतंत्रतायाः कथा एकत्र त्यागस्य हौतात्म्यस्य च वर्तते गौरवगाथा, अपरत्र आङ्ग्लेयानां विभेदं विदधातु शासनं संस्थापयतु इत्याख्यायाः नीतेः दुष्परिणामस्य हृदयोद्वेलकं विद्यते विवरणमात्रमपि। वस्तुतस्तदीयनीत्याः अस्याः परिणतिः अन्ततो गत्वा भारतस्य विभाजनरूपेण एव भूता। समग्रतो धर्ममाधृत्य न केवलं भारतस्य विभाजनमेव आङ्ग्लैर्विहितम्, अपि तु सम्पूर्णमपि राष्ट्रं हिंसाप्रते साम्प्रदायिके संघर्षे अग्निसादिव कृतम्। भारतम् एकस्मिन् पक्षे तु स्वतन्त्रतायाः प्रभातमासीत् पश्यत्, पक्षान्तरे च परं तदीय प्रतिनगरमेव साम्प्रदायिकसङ्घर्षेण आसीत् प्रज्वलितम्। भारतीयसीमापारात् लक्षसङ्ख्याकाः हिन्दुसिक्खशरणार्थिनः स्वीयं सर्वस्वं विहाय भारते प्रविशन्तः आसन्। एवं प्रतिभाति स्म यत् सर्वमपि विशीर्णं विकीर्णमेव स्यात्, परम् एतादृशे सङ्कटे दुरापन्ने सति सुदृढं प्रग्रहं सम्पादयन् सुस्थितेः स्वरूपं सन्धारयंश्च भारतीयपटले समक्षमायातः भारतस्य प्रथमो गृहमन्त्री सरदार पटेलः। यदीय विलक्षण नेतृत्व क्षमता द्वारा सुदृढ़ेच्छा शक्ति बलाच्च तात्कालिकी विषमा स्थिति समीभूता। परम सरदार पटेल सम्मुखं समाह्वान संकुलानां समापनं साम्प्रतमपि क्व जायमानम् आसीत्। साम्प्रदायिकः संघर्षः शरणार्थी समस्या च कथञ्चित् नियन्त्रणे आस्ताम्, परम् एतन्मध्ये एव विकरालं समस्यान्तरमपि भारतस्य अस्तित्वं परीक्षमाणमासीत्। तच्चासीत् पञ्चषष्ट्यधिकपञ्चशतप्रान्तानां तात्कालिके भारते विलयवलितम्। आङ्ग्लैः न केवलं तात्कालिकं भारतं विभज्य स्वतन्त्रराष्ट्रद्वयमेव निर्मितम्, अपि तु पञ्चषष्ट्यधिकपञ्चशतसङ्ख्याकाः लघुकायिकाः प्रान्ताः अपि स्वतन्त्रीकृताः। एवं भूते परीक्षापरे काले सरदार पटेलेन अद्भुतदूरदर्शितायाः नेतृत्वक्षमतायाश्च परिचयं प्रदाय महाराज नवाब सदृशाः लघुशासकाः अखण्डे भारते विलयार्थं साफल्येन प्रबोधिताः। सत्यप्येवं साम्प्रतमपि प्रान्तत्रयमासीत् तादृशं यत् भारते विलयसम्बद्धां नीतिं साक्षात् न्यक्कृतवत्। तच्च प्रान्तत्रयमासीत् पश्चिमदिशि जूनागढ़नामकं, दक्षिणस्यां दिशि हैदराबादाख्यम्, अथ उत्तरदिशि कश्मीरसंज्ञकम्। सरदार पटेलेन ततः जूनागढ़ हैदराबादयोः नवाबाभिधशासकयोः हठपरं निर्णयं प्राबल्येन विदलय्य प्रान्तद्वयमेव भारते योजितम्। परम् एतन्मध्ये कश्मीरप्रान्तः पाकिस्तानेन आक्रान्तः, पाकिस्तानीयं सैन्यं श्रीनगरद्वारं यावदासीत् प्रविष्टम्। ईदृश्यां विपरीतस्थित्यामपि सरदार पटेलेन न कथञ्चिदपि पराजयः उररीकृतः। असौ कश्मीरस्य राजानं हरिसिंहं भारते विलयार्थं सहमतं विधाय तत्क्षणमेव भारतीयसैन्यं कश्मीरसंरक्षणार्थं सम्प्रेषितवान्। अथ भारतीयैः शूरवीरैः पाकिस्तानीयम् आततायि सैन्यं कश्मीरस्य बृहद्भागात् अपसार्य पाकिस्तानीयाभीष्टम् असफलमेव कारितम्। भारतस्य स्वातन्त्र्यात् परं केवलं वर्षत्रयं यावदेव जीवितो वातिष्ठत भारतीयो द्वितीयो जननायकः
सरदार पटेलः परम् एतस्मिन्नेव वर्षत्रयान्तराले तेन तादृशं सुदृढं संप्रभुता संयुतं एकीकृतं च भारतं आधुनिकविश्वसमक्षमुपस्थापितं यत् सत्यपि वैविध्ये एकतायाः साक्षात् दिग्दर्शकमेव सिध्यति। एकता समुत्सवात्मकः सरदार पटेलस्य जन्मदिवसस्तु तदनुरूपमेव ऐक्योत्सवं सुदृढं विदध्यात्।